नमो भगवते वासुदेवाय। सूत उवाच महीपतिस्त्वथ तत्कर्मगर्ह्यं विचिन्तयन्नात्मकृतं सुदुर्मनाः। अहो मया नीचमनार्यवत्कृतं निरागसि ब्रह्मणि गूढतेजसि। ध्रुवं ततो मे कृतदेवहेलनाद्दुरत्यजं व्यसनन्नातिदीर्घात्। तदस्तु कामं त्वघनिष्कृताय मे यथा न कुर्यां पुनरेव मग्धा। अद्यैव राज्यं बलमृद्धकोशं प्रकोपितब्रह्मकुलानलो मे। दहत्वभद्रस्य पुनर्न मे भूत्पापीयसीधेर्द्विजदेवगोभ्यः। स चिन्तयन्नित्थमथा शृणोद्यथा मुनेः सुतोक्तो निर्ऋतिस्तक्षकाख्यः। स साधुमेनेन चिरेण तक्षकानलं प्रसक्तस्य विरक्तिकारणम्। अथो विहाये मम मुञ्चलोकं विमर्शितो हेयतया पुरस्तात्। कृष्णाङ्घ्रिसेवामधिमन्यमान उपाविशत्प्राजममर्त्यनद्या। या वै लसच्छ्रीतुलसी विमिश्रकृष्णाङ्घ्रिरेण्वभ्यधिकाम्बुनेत्री। पुनातिलोकानुभजत्र शेषान् कस्तान्न सेवेतमरिष्यमाणः। इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशं प्रति विष्णुपद्या। दध्यो मुकुन्दाङ्घ्रिमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गः। तत्रोपजग्मुर्भुवनं पुनाना महानुभावा मुनयः स शिष्याः। प्रायेण तीर्थाभिगमापदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः। अत्रिर्वसिष्ठश्च वनः शरद्वानरिष्टनेमिर्भृगुरङ्गिराश्च। पराशरो गाधिसुतोऽथ राम उतथ्यजिन्द्रप्रमदेध्मवाहौ। मेधातिथिर्देवल आर्ष्टिषेणो भारद्वाजो गौतमः पिप्पलादः। मैत्रेय और्वः कवशः कुम्भजो निर्द्वैपायनो भगवान्नारदश्च। अन्ये च देवर्षि ब्रह्मर्षिवर्या राजर्षिवर्या अरुणादयश्च। नानार्षेयप्रवरान् समेतानभ्यर्च्य राजा शिरसा ववन्दे। सुखोपविष्टेष्वथ तेषु भूयः कृतप्रणामः स्वचिकीर्षितं यत्। विज्ञापयामास विविक्तचेता उपस्थितोऽग्रेऽभिगृहीतपाणिः। राजोवाच अहो वयं धन्यतमा नृपाणां महत्तमानुग्रहणीयशीलाः। राज्ञाङ्कुलं ब्राह्मणपादशौचाद्दूराद्विसृष्टं बत गर्ह्यकर्म। तस्यैव मेघस्य परावरेशो व्यासक्तचित्तस्य गृहेष्वभीक्ष्णम्। निर्वेदमूलोद्विजशापरूपो यत्र प्रसक्तो भजमाशु धत्ते। तम्मोपजातं प्रतिजन्तु विप्रा गङ्गा च देवी धृतचित्तमीशे। द्विजोपसृष्टः कुहकस्तक्षको वा दशत्वलङ्गायत विष्णुगाथाः। पुनश्च भूयाद्भगवत्यनन्ते रतिः प्रसङ्गश्च तदाश्रयेषु। महत्सु यामुपयामि सृष्टिं मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः। इति स्म राजाध्यवसाय युक्तः प्राचीनमूलेषु कुशेषु धीरः। उदङ्मुखो दक्षिणकूल आस्ते समुद्रपत्न्याः स्वसुतन्यस्तभारः। एवञ्च तस्मिन्नरदेवदेवे प्रायोपविष्टे दिवि देवसङ्घाः। प्रशस्य भूमौ व्यकिरन् प्रसूनैर्मुदा मुहुर्दुन्दुभयश्च नेदुः। महर्षयो वै समुपागताये प्रशस्य साध्वित्यनुमोदमानाः। ऊचुः प्रजानुग्रहशीलसारायदुत्तमश्लोकगुणाभिरूपम्। न वा इदं राजर्षिवर्यचित्रं भवत्सु कृष्णं समनुव्रतेषु। ये ध्यासनं राजकिरीटजुष्टं सद्यो जहुर्भगवत्पार्श्वकामाः। सर्वे वयं तावदिहा स्महेद्य कलेवरं यावदसो विहाय। लोकं परं विरजस्कं विशोकं यास्यत्यजं भागवतप्रधानः। आश्रुत्य तदृषिगणवचः परीक्षित्समं मधुच्युद्गुरुचाव्यलीकम्। आभाषतैनानभिनन्द्य युक्तान् शुश्रूषमाणश्चरितानि विष्णोः।
समागताः सर्वतयेव सर्वे वेदा यथा मूर्तिधरास्त्रिपृष्ठे नेहाथवामुत्र च कश्चनार्थऋते परानुग्रहमात्मशीलम् ततश्च वः पृच्छमिमं विपृच्छे विश्रभ्य विप्रा इति कृत्यताया सर्वात्मनां म्रियमाणैश्च कृत्यं शुद्धं च तत्रामृषताभियुक्ताः तत्राभवद्भगवान् व्यासपुत्रो यदृच्छया गामटमानोऽनपेक्षः अलक्ष्यलिङ्गो निजलाभतुष्टो वृतश्च बालैरवधूतवेषः तन्द्व्यष्टवर्षं सुकुमारपादकरोरुबाह्वं सकपोलगात्रम् चार्वायताक्षोन्नसतुल्यकर्णशुभ्राननं कम्बुसुजातकण्ठम् निगूढजत्रुं पृथुतुङ्गवक्षसमावर्तनाभिं बलिवल्गूदरं च दिगम्बरं वक्त्रविकीर्णकेशं प्रलम्बबाहुं स्वमरोत्तमाभम् श्यामं सदा पीच्यवयोऽङ्गलक्ष्म्या स्त्रीणां मनोज्ञं रुचिरस्मितेन प्रत्युत्थितास्ते मुनयश्वासनेभ्यस्तल्लक्षणज्ञा अपि गूढवर्चसम् स विष्णुरातोऽतिथय आगताय तस्मै सपर्यां शिरसा जहार ततो निवृत्ता ह्यबुधा स्त्रियोर्भका महासने सोपविवेशपूजितः स संवृतस्तत्र महान् महीयसां ब्रह्मर्षिराजर्षिदेवर्षिसङ्घैः व्यरोचतालं भगवान् यथेन्दुर्ग्रहर्क्षतारानिकरैः परीतः प्रशान्तमासीनमकुण्ठमेधसं मुनिनृपो भागवतोऽभ्युपेत्य प्रणम्य मूर्ध्ना वहितः कृताञ्जलिर्नत्वा गिरासो नृतयान्वपृच्छत् परीक्षिदुवाच अहो अद्य वयं ब्रह्मन् सत्सेव्याः क्षत्रबन्धवः कृपयातिथिरूपेण भवद्भिस्तीर्थकाः कृताः येषां संस्मरणात् पुंसां सद्यः शुध्यन्ति वै गृहाः किं पुनर्दर्शनस्पर्शपादशौचासनादिभिः सान्निध्यात्ते महायोगिन् पातकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसां विष्णोरिव सुरेतराः अपि मे भगवान् प्रीतः कृष्णः पाण्डुसुतप्रियः पैतृष्वसेजप्रीत्यर्थं तद्गोत्रस्यात्तबान्धवः अन्यथा ते व्यक्तगतेर्दर्शनं न कथं नृणां नितरां म्रियमाणानां संसिद्धस्य वनीयसः अतः पृच्छामि संसिद्धिं योगिनां परमं गुरुं पुरुषस्येह यत्कार्यं म्रियमाणस्य सर्वथा यच्छ्रोतव्यमथो जप्यं यत्कर्तव्यं नृभिः प्रभो स्मर्तव्यं भजनीयं वा ब्रूहि यद्वा विपर्ययम् नूनं भगवतो ब्रह्मन् गृहेषु गृहमेधिनां न लक्ष्यते ह्यवस्थानमपि गोदोहनं क्वचित् सूत उवाच एवमाभाषितः पृष्टः स राज्ञा श्लक्ष्णया गिरा प्रत्यभाषत धर्मज्ञो भगवान् बादरायणिः इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां प्रथमस्कन्धे शुकागमनं नामैकोनविंशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।